इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः जतिन शर्मा। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी कतरदेशस्य अमीर शेख तमीम बिन हमद अल ताहनी इत्यनेन सह द्विपाक्षिकीं वार्तां साधितवान्। भाजपेति दलस्य वरिष्ठनेता नन्दकिशोर यादवः अद्य सर्वसम्मत्या बिहार विधानसभाध्यक्षत्वेन चितः। सर्वोच्चन्यायालयेन राजनीतिकानुदानाय नैर्वाचनिकबन्धपत्रयोजना निरस्तीकृता। पुरुषाणां हॉकी प्रो लीग इत्यस्यां हॉकी प्रतिस्पर्धायाम् अद्य भारतीयदलस्य स्पर्धा भुवनेश्वरनगरे ऑस्ट्रेलियादलेन सह भविष्यति। अपि च क्रिकेटनिकषस्पर्धायां भारत इंग्लैण्डयोः मध्ये तृतीया स्पर्धा सौराष्ट्र क्रिकेट एसोसिएशन क्रीडाङ्गणे जायमाना अस्ति। अथ वार्ताः विशदीकृत्य। प्रधानमन्त्री नरेन्द्र मोदी कतरदेशस्य अमीर शेख तमीम बिन हमद अल ताहनी इत्यनेन सह द्वैपाक्षिकीं वार्तां साधितवान्। अर्थव्यवस्थायाः संवर्धनाय आर्थिकक्षेत्रेष्वपि सुदृढीकरणं चर्चायाः केन्द्रबिन्दवः आसन्। अयं कतर भारतदेशयोर्मध्ये सम्बन्धान् दृढीकर्तुं पदक्षेपो विद्यते। ह्यः प्रधानमन्त्री मोदी दोहायां कतरदेशीयेन समकक्षेण शेख मोहम्मद बिन अब्दुल रहमान अल थानी इत्यनेन सहापि मेलनं कृतवान्। प्रधानमन्त्रिणा ह्यः रात्रौ कतरदेशीयेन प्रधानमन्त्रिणा आयोजितं रात्रिभोजनमपि स्वीकृतम्। प्रधानमन्त्री समुदीरितवान् यत् तस्य एषा यात्रा भारत कतरदेशयोर्मध्ये मैत्रीभावं प्रपूरिता अस्ति। भाजपेति दलस्य वरिष्ठनेता नन्दकिशोर यादवः अद्य सर्वसम्मत्या बिहार विधानसभाध्यक्षत्वेन चितः। अद्य संजाते राज्यस्य विधानसभायाः विशिष्टोपवेशने एषा नैर्वाचनिकी प्रक्रिया सम्पूरिता। मतदानानन्तरं विपक्षपक्षयोः नेतारः तस्मै वर्धापनानि प्रदत्तवन्तः। मुख्यमन्त्री नीतीशकुमारः विपक्षस्य नेता तेजस्वी प्रसाद यादवश्च चितम् अध्यक्षं समीपं शुभकामनायै गतवन्तौ। तदनन्तरम् अध्यक्षेण श्रीयादवेन प्रतिपादितं यत् असौ पक्षपातेन विनैव सदनस्य नियमानुसारं प्रक्रियानुसारञ्च सदनस्य सकारात्मककार्याचरणाय प्रयासं विधास्यति। सप्तमवारं विधायकः श्रीयादवः पटना साहिब विधानसभाक्षेत्रस्य प्रतिनिधित्वं करोति। तस्य पार्श्वे राज्यसभा सर्वकारस्य विभिन्नाः विभागाः अपि सन्ति। सर्वोच्चन्यायालयेन राजनीतिकानुदानाय नैर्वाचनिकबन्धपत्रयोजना निरस्तीकृता। शीर्षन्यायालयस्य पञ्चसमूहात्मकन्यायाधीशानाम् एकेन पीठेन निगदितं यत् इयं योजना नागरिकाणां सूचनाधिकारम् उल्लङ्घयति। सर्वोच्चन्यायालयेन भारतीय स्टेट बैंकः कथितः यत् शीघ्रमेव एतानि बन्धपत्राणि निषेधितानि भवितव्यानि। अपि च अनेन माध्यमेन कृतस्य अनुदानस्य विवरणं भारतस्य निर्वाचनायोगाय प्रदातव्यम्। न्यायालयेन स्वीकृतं यत् अवैधप्रकारेण नियोजितस्य धनस्य प्रतिकूलाचरणाय दानदातॄणां परोक्षभावानां स्थापनाय च घोषितोद्देश्यम् अस्याः योजनायाः समर्थनं नैव कर्तुं शक्नुवन्ति। शीर्षन्यायालयेन प्रोदीरितं नैर्वाचनिकपत्रम् अवैधधनानां नियन्त्रणाय एकमात्रं विधिः नैव भवति। ध्यातव्यमस्ति यत् इयं योजना या सर्वकारेण 2018 जनवरी मासस्य द्वितीये दिनाङ्के अधिसूचितासीत् सा राजनीतिकानुदाने पारदर्शिताम् आनेतुं राजनीतिकदलेभ्यः प्रदीयमानस्य मुद्रादानस्य विकल्परूपेण प्रस्तुतासीत्। प्रधानमन्त्री श्वः दृश्यश्रव्य अन्तर्जालमाध्यमेन विकसित भारत विकसित राजस्थान कार्यक्रमं सम्बोधयिष्यति। कार्यक्रमावधौ प्रधानमन्त्री 17 कोटिरूप्यकाणां विभिन्नासां विकासात्मकपरियोजनानाम् उद्घाटनं शिलान्यासं च करिष्यति। एतासु मार्ग परिवहन रेलमार्ग सौरोर्जा ऊर्जान्तरण पेयजलापूर्ति प्राकृतिकवातीयेन्धनाः परियोजनाः समाविष्टाः सन्ति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः
आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.com इत्यत्र अथ न्यूज़ ऑन AIR चलदूरभाषीयतन्त्रांशे अपि समुपलब्धो भविष्यति। केन्द्रीय कौशल विकास उद्यमिता मन्त्री धर्मेन्द्र प्रधानः अद्य विकसितराष्ट्रस्य निर्माणाय देशस्य युवशक्तेः कार्यबलसंवर्धनस्य आवश्यकतायै बलं प्रदत्तवान्। नवदिल्ल्याः उद्योगसहभागिकार्यक्रमस्य विकसितभारतम् इत्यमुं सम्बोधयन् मन्त्रिणा प्रोक्तं यत् भारतदेशः तादृशः देशो वर्तते येन कौशलाय, पुनर्कौशलाय, उन्नयनकौशलाय च ध्यानं प्रदीयते। सेनाप्रमुखः जनरल मनोज पाण्डे इत्येषः अमेरिकीयसमकक्षेण जनरल रैण्डी जॉर्ज अन्यवरिष्ठाधिकारिभिश्च सह वाशिङ्ग्टन् नगरे चर्चां विहितवान्। भारतीयसेनया समाजान्तर्जालिकमाध्यमेन एकस्मिन् आधिकारिकसन्देशे प्रोक्तं यत् चर्चायाः उद्देश्यस्तावत् वैश्विकशान्त्यर्थं सुरक्षामालक्ष्य परस्परं प्रतिबद्धतायाः संवर्धनम् इत्यासीत्। जनरल पाण्डे इत्येषः फरवरी मासस्य 13 दिनाङ्कात् 4 दिवसात्मक अमेरिकी यात्रायाम् अस्ति। स्वीययात्रावधौ तेन फोर्ट मायर्स स्थलं सम्प्राप्य आर्मी ऑनर गार्ड इत्यस्य समीक्षापि विहिता। तेन वाशिङ्ग्टन् DC स्थले भारतीयदूतावासस्यापि यात्रा कृता। पूर्व उपराष्ट्रपतिः M वेङ्कय्या नायडू मानवारोग्याय गुणवत्तापूर्णं सुरक्षितं च मांसोत्पादनार्थं बलं प्रदत्तवान्। श्रीनायडू अद्य बेङ्गलूरुनगरे एवियन् हेल्थ समाह्वानानि अवसराश्च अस्मिन् विषये द्विदिवसीय WVPA सम्मेलनस्य उद्घाटनावसरे प्रोक्तवान्। तेन ग्रामीणनगरीयार्थव्यवस्थायां कुक्कुटपालनस्य भूमिकायां बलं प्रदत्तम्। अस्मिन् सम्मेलने देशविदेशस्थाः प्रख्यातवैज्ञानिकाः, उद्योगप्रतिनिधयः, शिक्षाविदः, छात्राः, नीतिनिर्मातारः सहैव 200 प्रतिनिधयः भागं भजमानाः सन्ति। विश्व पशुचिकित्सा पोल्ट्री एसोसिएशन एवं राष्ट्रीय पशुपोषण एवं शरीर क्रिया विज्ञान संस्थानम् इत्येताभ्यां संयुक्तरूपेण अस्य सम्मेलनस्य आयोजनं विधीयते। उत्तराखण्डराज्ये भारतीय जनता पार्टीति दलस्य प्रदेशाध्यक्षेण महेन्द्र भट्टेन अस्मात् राज्यात् राज्यसभानिर्वाचनाय देहरादूननगरे स्वीयनामाङ्कनं प्रपूरितम्। अवसरेऽस्मिन् मुख्यमन्त्री पुष्कर सिंह धामी, प्रदेशप्रभारी दुष्यंत कुमार गौतमः, प्रदेशमहासचिवः अजय कुमारः, टिहरी क्षेत्रस्य सांसदः माला राज्यलक्ष्मी शाहः च उपस्थिताः आसन्। राज्यसभानिर्वाचनं मासस्यास्य 27 तिथौ भविष्यति। सूचनाप्रसारणमन्त्री अनुरागसिंह ठाकुरः प्रोक्तवान् यत् भारतं प्रसारणक्षेत्रस्य केन्द्रत्वेन स्थानं प्राप्नोति। सः सबलं प्रत्यपादयत् यत् प्रसारणोद्योगेन अत्याधुनिकम् एवं स्थिरप्रौद्योगिकीनां साहाय्येन आगामिवंशेभ्यः अपि अवधानं करणीयम्। मन्त्रिणा अद्य नवदिल्ल्यां प्रसारण एवं सञ्चारप्रौद्योगिक्याः 28तमे अन्ताराष्ट्रियसम्मेलने एतत् निगदितम्। तेनोदीरितं यत् प्रसारणोद्योगेन समाजे प्रत्येकवर्गस्य आवश्यकतां पूरयितुं ध्यानं दातव्यम्। पुरुषाणां हॉकी प्रो लीग इत्यस्यां हॉकी प्रतिस्पर्धायाम् अद्य भारतीयदलस्य स्पर्धा भुवनेश्वरनगरे ऑस्ट्रेलियादलेन सह भविष्यति। प्रतिस्पर्धेयम् ओडिशायाः कलिङ्ग हॉकी क्रीडाङ्गणे सायं 7 भविष्यति। भारतीयदलेन स्वीयविगतायां प्रतिस्पर्धायां नीदरलैण्ड्दलं पराजितम् आसीत्। क्रिकेट निकष प्रतिस्पर्धायां भारत इंग्लैण्डयोः मध्ये तृतीया स्पर्धा सौराष्ट्र क्रिकेट एसोसिएशन क्रीडाङ्गणे जायमानास्ति। भारतदलेन पणकं विजित्य आदौ वल्लक्रीडनस्य निश्चयः कृतः। प्राप्तसूचनानुसारं भारतेन 5 क्रीडकानां हानिपुरस्सरं 26,300 धावनाङ्काः निर्मिताः आसन्। इति वार्ताः।